हनुमान जी का यह चमत्कारी मंत्र आपके जीवन में एक ऐसी सकारात्मक ऊर्जा का संचार करेगा कि अभी से करोड़ों का धन दौलत पाने का हर रास्ता पूरी तरह साफ हो जाएगा भक्तों। क्योंकि प्राचीन आध्यात्मिक मान्यताओं और सिद्ध ग्रंथों के अनुसार हनुमान जी केवल संकटों को हरने वाले ही नहीं, बल्कि अचिंत्य वेग यानी कल्पना से भी तेज गति से फल देने वाले देवता हैं। शास्त्रों में उन्हें कनकरुचिर गात्रं कहा गया है, जिसका अर्थ है स्वर्ण जैसी आभा वाले प्रभु, जो अपने भक्तों को निमेष मात्र यानी पलक झपकते ही बहुवित्तम यानी अत्यधिक धन और वैभव प्रदान करने का सामर्थ्य रखते हैं। आज हम उसी महाशक्तिशाली हनुमान मंत्र का पाठ करेंगे जो आपके कर्म क्षेत्र में सोए हुए ऐश्वर्य को अविलंब जगाकर अपार मुद्रा राशि प्राप्त करने के योग बनाने का सामर्थ्य रखता है। भक्तों, यह मंत्र आपके आर्थिक जीवन की हर सूक्ष्म बाधा को काटकर नवनिधि के स्वामी हनुमान जी की कृपा से आपके हाथों में सुख समृद्धि की चाबी सौंप देता है। इस दिव्य मंत्र के प्रभाव से आपकी समस्त दुर्गति और दरिद्रता का भंजन हो जाता है और कपिराज की करुणा से करोड़ों का धन आने के वे मार्ग भी खुल जाते हैं जो अब तक आपकी नजरों से ओझल थे। तो आइए इस मंगलकारी मंत्र उच्चारण पाठ को बजाकर पूरी श्रद्धा के साथ संख्या के अनुसार पूरा 108 बार श्रवण करें। हनुमान जी की शक्ति अभी से आपके जीवन में धन आने के रास्ते को साफ कर अपार धन दौलत से परिपूर्ण करना प्रारंभ कर देगी। भक्तों, सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मंदिरे सुप्रतिष्ठं कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मंदिरे सुप्रतिष्ठं कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मंदिरे सुप्रतिष्ठं कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं यो निमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ। हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम्। प्रदिशति बहुवितम योनिमेषात् सुभक्ते नमति पवन पुत्रम सिद्धि बुद्धि प्रदम तम। ॐ हम हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवितम योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धि बुद्धि प्रदम तम्। ॐ हम हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवितम योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धि बुद्धि प्रदम तम्। ॐ हम हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवितम योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धि बुद्धि प्रदम तम्। ॐ हम हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवितम योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धि बुद्धि प्रदम तम्। ॐ हम हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवितम योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धि बुद्धि प्रदम तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ। हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थबाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम् ऐश्वर्यम् अविलम्बं जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भञ्जन कुरु श्रियम् अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षं मम मन्दिरे सुप्रतिष्ठं कुरु महासम्पत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधां छित्त्वा छित्त्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिं मम हस्ते अर्पय अर्पय सकल दुर्गतिं भंजन कुरु श्रियम अचिन्त्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ। हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। कनकरुचिरगात्रं सर्वदाभीष्टदात्रं नतजनहितकारिं भीमवेगं महान्तम् प्रदिशति बहुवित्तं योनिमेषात् सुभक्ते नमति पवनपुत्रं सिद्धिबुद्धि प्रदं तम्। ॐ हं हनुमते मम अर्थ बाधाम छित्वा छित्वा मम कर्म क्षेत्रे सुप्तम ऐश्वर्यम अविलंबम जाग्रय जाग्रय नाशय नाशय नवनिधि स्वामिने मारुतात्मजाय अपार मुद्रा राशिम मम हस्ते अर्पय अर्पय सकल दुर्गतिम भंजन कुरु श्रियम अचिंत्य वेगेन वर्धय वर्धय कपिराज करुणा कटाक्षम मम मंदिरे सुप्रतिष्ठम कुरु महासंपत्ति प्रदाय स्वाहा। यदि आप भी चाहते हैं कि महाबली की कृपा से आपके जीवन में हमेशा धन दौलत का आगमन होता रहे, तो अपनी मेहनत पर अटूट भरोसा रखें और 11 से 108 दिनों तक इस मंत्र पाठ को रोज एक बार पूरा सुने। वीडियो को लाइक और शेयर करें और यदि आप इस दरबार में पहली बार पधारे हैं तो चैनल को सब्सक्राइब कर दरबार की घंटी जरूर बजाएं। धैर्य रखें, पवन पुत्र का आशीर्वाद आप पर सदैव बनी रहेगी भक्तों।